हरिओम। नारद भक्ति सूत्र एक पवित्र और महत्वपूर्ण ग्रंथ है जिसे महान ऋषि नारद द्वारा रचा गया माना जाता है। इसमें 84 सूत्र है जो भक्ति के स्वरूप, महत्व, अभ्यास और फल का वर्णन करते हैं। नारद जी को चिरंजीवी और देवताओं का ऋषि माना जाता है। वे भगवान विष्णु के सबसे बड़े भक्त और संदेश वाहक है। अब प्रस्तुत है प्रथम अध्याय, परभक्ति स्वरूपम। अथातो भक्तिं व्याख्यास्यामः सा त्वस्मिन् परप्रेमरूपा अमृतस्वरूपा च यल्लब्ध्वा पुमान् सिद्धो भवति अमृतो भवति तृप्तो भवति यत्प्राप्य न किञ्चिद् वाञ्छति न शोचति न द्वेष्टति न रमते नोत्साही भवति यज्ञात्वा मत्तो भवति स्तब्धो भवति आत्मारामो भवति सा न कामयमाना निरोधरूपत्वात् निरोधस्तु लोकवेदव्यापारन्यासः तस्मिन्नन्यता तद्विरोधीषु दासीनता च अन्याश्रयाणां त्यागोऽनन्यता लोकवेदेषु तदनुकूलाचरणं तद्विरोधीषु दासीनता भवतु निश्चयदार्ढर्यादूर्ध्वं शास्त्ररक्षणम् अन्यथा पातित्यशङ्कया लोकोऽपि तावदेव भोजनादि व्यापास्त्वा शरीरधारणावधि तल्लक्षाणि वाच्यन्ते नानामतभेदात् पूजादिष्वनुराग इति पारशर्यः कथादिष्विति गर्गः आत्मरत्यविरोधिनीति शाण्डिल्यः नारदस्तु तदर्पिताखिलाचारता तद्विस्मरणे परमव्याकुलतेति अस्त्येवमेवं यथा व्रजगोपिकानां तत्रापि न माहात्म्यज्ञानविस्मृत्यपवादः तद्विहीनं जारणामिव नास्त्येव तस्मिन् तत्सुखसुखित्वम्। ओ द्वितीयोऽध्यायः परभक्ति महत्वम्। सा तु कर्मज्ञानयोगेभ्योऽप्यधिकतरा फलरूपत्वात् ईश्वरस्याप्यभिमानद्वेषित्वात् दैन्यप्रियत्वाच्च तस्याः ज्ञानमेव साधनमित्येके अन्योन्याश्रयत्वमित्यन्ये स्वयं फलरूपतेति ब्रह्मकुमारः राजगृहभोजनादिषु तथैव दृष्टत्वात् न तेन राजा परितोषः क्षुक्षान्तिर्वा तस्मात् सैव ग्राह्या मुमुक्षुभिः। ॐ तृतीयोऽध्यायः भक्तिसाधनानि। तस्याः साधनानि गायन्त्याचार्यः तत्तु विषयत्यागात् सङ्गत्यागाच्च अव्यावृतभजनात् लोकेऽपि भगवद्गुणश्रवणकीर्तनात् मुख्यतस्तु महत्कृपयैव भगवत्कृपालेशाद्वा महत्सङ्गस्तु दुर्लभो गम्यो मोघश्च लभ्यतेऽपि तत्कृपयैव तस्मिंस्तज्जने भेदभावात् तदेव साध्यतां दुस्सङ्गः सर्वथैव त्याज्यः कामक्रोधमोहस्मृतिभ्रंशबुद्धिनाशकारणत्वात् तरङ्गायितापि मे सङ्गात् समुद्रायन्ते कस्तरति मायां यः सङ्गं त्यजति यो महानुभावं सेवते निर्ममो भवति यो विविक्तस्थानं सेवते यो लोकबन्धमुन्मूलयति निस्त्रैगुण्यो भवति योगक्षेमं त्यजति यः कर्मफलं त्यजति कर्माणि सन्न्यस्यति ततो निर्द्वन्द्वो भवति यो वेदानपि सन्न्यस्यति केवलमविच्छिन्नानुरागं लभते स तरति स लोकांस्तारयति। ॐ चतुर्थोऽध्यायः प्रेम निर्वचनम्। अनिर्वचनीयं प्रेम स्वरूपं मूकास्वादनवत् प्रकाशते क्वापि पात्रे
गुणरहितं कामनारहितं प्रतिक्षणवर्धमानं विच्छिन्नं सूक्ष्मतरम् अनुभवरूपं तत्प्राप्य तदेवावलोकति तदेव शृणोति तदेव भाषयति तदेव चिन्तयति गौणी त्रिधा गुणभेदातार्तादिभेदाद् वा उत्तरस्मादुत्तरस्मात् पूर्वपूर्वश्रेयाय भवति अन्यमात् सौलभं भक्तौ प्रमाणान्तरस्यानपेक्षत्वात् स्वयं प्रमाणत्वात् शान्तिरूपात् परमानन्दरूपाच्च लोकहानौ चिन्ता न कार्या निवेदितात्मलोकवेदत्वात् नैतत्सिद्धौ लोकव्यवहारो हेयः किन्तु फलत्यागः तत्साधनं च स्त्रीधननास्तिकचरित्रं न श्रवणीयम् अभिमानदम्भादिकं त्याज्यं तदर्पिताखिलाचारः सनकामक्रोधाभिमानादिकं तस्मिन्नेव करणीयम् त्रिरूपभङ्गपूर्वकं नित्यदास्य नित्यकान्ता भजनात्मकं प्रेमकार्यं प्रेमैव कार्यम्। ओम। पंचमोऽध्यायः मुख्य भक्ति महिमा। भक्त एकान्तिनो मुख्यः कण्ठावरोधरोमांश्रुभिः परस्परं लपमानः पावयन्ति कुलानि पृथिवीं च तीर्थि कुर्वन्ति तीर्थानि सुकर्मि कुर्वन्ति कर्माणि सच्छास्त्रि कुर्वन्ति शास्त्राणि तन्मयः मोदन्ते पितरो नृत्यन्ति देवतः सनाथ चेयं भूर्भवति नास्ति तेषु जातिविद्या रूपकुलधनक्रियादिभेदः ततस्तदीयः वादुनावलम्ब्यः बाहुल्यावकाशत्वादनीयत्वाच्च भक्तिशास्त्राणि मननीयानि तदुद्बोधकर्माणि करणीयानि सुखदुःखेच्छालाभादित्यक्ते काले प्रतीक्षमाणे क्षणार्धमपि व्यर्थं न नेयम् अहिंसा सत्यशौचदयास्तिक्यादिचरित्राणि परिपालनीयानि सर्वदा सर्वभावेन निश्चितैर्भगवानेव भजनीयः संकीर्त्यमानः शीघ्रमेवाविर्भवत्यनुभावयति भक्तान् त्रिसत्यस्य भक्तिरेव गरीयसी भक्तिरेव गरीयसी गुणमाहात्म्यासक्ति रूपशक्ति पूजाशक्ति स्मरणाशक्ति दास्याशक्ति सख्याशक्ति वात्सल्यशक्ति कान्ताशक्ति आत्मनिवेदनाशक्ति तन्मयाशक्ति परमविरहाशक्तिरूपा एकधा अपि एकादशधा भवति इत्येवं वदन्ति जनजल्पनिर्भयः एकमतः कुमारव्यासशुकशाण्डिल्य गर्गविष्णु कौण्डिन्यशेषोद्धवारुणि बलिहनुमद्विभीषणादयो भक्त्याचार्यः य इदं नारद प्रोक्तं शिवानुशासनं विश्वसिति श्रद्धसे स भक्तिमान् भवति सह प्रेष्ठं लभते सह प्रेष्ठं लभते। ओम।